धम्मं शरणं गच्छामि संघं शरणं गच्छामि द्वितीयम्पि बुद्धं शरणं गच्छामि द्वितीयम्पि धम्मं शरणं गच्छामि द्वितीयम्पि संघं शरणं गच्छामि तृतीयम्पि बुद्धं शरणं गच्छामि तृतीयम्पि धम्मं शरणं गच्छामि तृतीयम्पि संघं शरणं गच्छामि। ओकास अहं वन्ति ईशरणेन सद्धिं उपज्य सामनेर दशशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं वेद मे भन्ति द्वितीयम्पि ओकास अहं वन्ति ईशरणेन सद्धिं उपज्य सामनेर दशशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं वेद मे भन्ति तृतीयम्पि ओकास अहं वन्ति ईशरणेन सद्धिं उपज्य सामनेर दशशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं वेद मे भन्ति।